इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नार। प्रधानमन्त्रिणा नरेन्द्र मोदिना पश्चिम एशिया क्षेत्रे शान्तिं पुनः स्थापयितुं संवादस्य कूटनीतेः च आह्वानं कृतम्। पश्चिम एशियायां वर्तमानस्य संघर्षस्य विषये राज्यसभायां भाषमाणः अस्मिन् विषये भारतस्य स्थितिं स्थापयन् श्रीमोदी अवदत् यत् भारतं समवाहनं न्यूनं कर्तुं होर्मुज़ जलसन्धेः पुनः उद्घाटनस्य च विषयम् उत्थापितम्। प्रधानमन्त्री श्रीमोदी अवदत् यत् अस्मिन् युद्धकाले अपि भारतीय नौकायानानां सुरक्षित सञ्चारं सुनिश्चेतुं कूटनीतिमाध्यमेन भारतं निरन्तरं प्रयत्नवानः अस्ति। श्रीमोदी अवदत् यत् पश्चिम एशिया देशे वर्तमानं युद्धम् इदानीं चतुर्थे सप्ताहे प्रचलति, येन सम्पूर्णे विश्वे गम्भीरः ऊर्जा संकटः उत्पन्नः अस्ति। सः अवदत् यत् भारतस्य कृते अपि एषा स्थितिः चिन्तायाः विषयः अस्ति। अनेन द्वन्द्वेन व्यापारमार्गाः प्रभाविताः भवन्ति। सः अवदत् यत् अनेन पेट्रोल, डीजेल, गैस, उर्वरक इत्यादीनाम् आवश्यकवस्तूनां नियमितापूर्तिः बाधिता भवति। प्रधानमन्त्री अवदत् यत् प्रायः 1 कोटिः भारतीयाः गल्फ देशेषु निवसन्ति, कार्यं च कुर्वन्ति। सः अवदत् यत् तेषां जीवनस्य जीविकायाः च सुरक्षां सुनिश्चितं करणीया अपि भारतस्य कृते प्रमुखा चिन्ता अस्ति। सः अवदत् यत् द्वन्द्वस्य आरम्भादारभ्य अद्यावधि 75,000 भारतीयाः सुरक्षितरूपेण भारतं प्रत्यागताः। ईरान देशात् प्रायः 1,000-तोऽप्यधिकाः भारतीयाः च। प्रधानमन्त्री अवदत् यत् प्रशासनं प्रत्येकस्मिन् क्षेत्रे अन्येषु देशेषु निर्भरता न्यूनीकर्तुं निरन्तरं प्रयतमानः अस्ति। सः अवदत् यत् आत्मनिर्भरम् एव एकमात्रं व्यवहारमार्गः अस्ति। श्रीमोदी अवदत् यत् भारतम् अस्य सङ्कटकालस्य न्यूनतमं प्रतिकूलप्रभावं सम्मुखीकर्तुं निरन्तरं प्रयतमानोऽस्ति। सः अवदत् यत् भारतस्य अर्थव्यवस्थायाः आधाराः प्रबलाः सन्ति, तथा च प्रशासनं द्रुतगत्या परिवर्तमाना स्थितिं निकटतया निरीक्षमाणः अस्ति। सर्वोच्च न्यायालयेन निर्णयः प्रदत्तः यत् केवलं हिन्दू, सिख, बौद्ध मतानुयायिनः एव अनुसूचित जातिश्रेण्याः योग्याः सन्ति। न्यायालयेन स्पष्टीकृतं यत् अन्यं मतं प्रति यथा क्रिश्चियन् मतं प्रति धर्मान्तरणस्य अनन्तरम् अनुसूचित जातिस्थितिः तत्क्षणमेव पूर्णतया च नष्टा भवति। आसाम, केरलम, पुदुचेरी राज्यानां विधानसभा निर्वाचनानां नामाङ्कनपत्राणां परीक्षणं ह्यः समाप्तम्। नामाङ्कनपत्राणां प्रस्तुतीकरणं परह्यः समाप्तं। नामाङ्कन निराकरणस्य अन्तिमः दिवसः अद्य भवति। अग्रिमे मासे 9 दिनाङ्के द्वयोः राज्ययोः तथा केन्द्रशासितप्रदेशे च एकचरणे मतदानं भविष्यति। मतानां गणना मे मासस्य 4 दिनाङ्के भविष्यति। केंद्रीय कृषि मंत्री शिवराज सिंह चौहान अवदत् यत् केन्द्र सर्वकारस्य निरन्तर प्रयासानां कारणात् देशे कृषकाणाम् आयः वर्धितः अस्ति। लोकसभायां प्रश्नोत्तरकाले अनुपूरक प्रश्नस्य उत्तरं ददत् श्री चौहान अवदत् यत् कृषकाणाम् आयः न केवलं द्विगुणम् अपितु अनेकेषु प्रकरणेषु त्रिगुणम् अष्टगुणं यावत् वर्धितम्। रक्षामन्त्रिणा राजनाथ सिंहेन वैश्विक क्षेत्रीय सुरक्षा विकासानां दृष्ट्या उच्चस्तरीय समीक्षा सभायाः अध्यक्षता कृता। एषा समीक्षा सभा तदा अभवत् यदा वर्तमानः पश्चिम एशिया संघर्षः चतुर्थे सप्ताहे प्रविष्टम्, येन वैश्विक व्यापारमार्गाः विशेषतः होर्मुज़ जलसन्धि द्वारा महत्वपूर्णरूपेण बाधिताः भवन्ति। सभायां रक्षा क्षेत्रस्य नैके अधिकारिणः उपस्थिताः आसन्। केन्द्रीय रेल मंत्री अश्विनी वैष्णवः भारतीय रेल विभागस्य अस्य वर्षस्य नवदिल्ल्यां
द्विपञ्चाशत् सप्ताहेषु 250 परिष्काराणां घोषणाम् अकरोत्। निर्वाचन आयोगेन निर्वाचनसज्जतायाः मूल्यांकनं कर्तुं समन्वयं स्थापयितुं हिंसां मुक्तं प्रलोभनं मुक्तं च निर्वाचनं सुनिश्चेतुं मतदानस्य कृते निर्दिष्टानां पञ्चराज्यानां तथा तेषां द्वादश सीमायुक्तानां राज्यानां केन्द्रशासितप्रदेशानां च वरिष्ठ अधिकारिभिः सह समीक्षा सभा आयोजिता। भारत ऋतुविभागेन आगामि दिनद्वयोः केरलं माहे प्रदेशयोः उष्ण आर्द्र ऋतोः पूर्वानुमानं प्रकटितम्। आन्ध्रप्रदेशे मराठावाडायाम् आन्ता कर्णाटके तटीय कर्णाटके मध्यप्रदेशे उपहिमालयी पश्चिमबङ्गे सिक्किम प्रदेशे पूर्वोत्तर राज्येषु च मेघगर्जनस्य विद्युत्स्खलनस्य च पूर्वानुमानम् अपि विभागेन कृतम्। इति वार्ताः। धन्यवादाः।